ओम श्री परमात्मने नमः। ओम श्री परमात्मने नमः। अथ सप्तमोऽध्यायः। अथ सप्तमोऽध्यायः। श्री भगवान उवाच। श्री भगवान उवाच। मय्यासक्तमनः पार्थ। मय्यासक्तमनः पार्थ। योगं युञ्जन्मदाश्रयः। योगं युञ्जन्मदाश्रयः। असंशयं समग्रं माम्। असंशयं समग्रं माम्। यथा न्यास्यसि तच्छृणु। यथा न्यास्यसि तच्छृणु। श्री भगवान उवाच। मय्यासक्तमनः पार्थ। योगं युञ्जन्मदाश्रयः। असंशयं समग्रं माम्। यथा न्यास्यसि तच्छृणु। ज्ञानं तेऽहं सविज्ञानम्। ज्ञानं तेऽहं सविज्ञानम्। इदं वक्ष्याम्यशेषतः। इदं वक्ष्याम्यशेषतः। यज्ञात्वा नेह भूयोऽन्यत्। यज्ञात्वा नेह भूयोऽन्यत्। ज्ञातव्यम् अवशिष्यते। ज्ञातव्यम् अवशिष्यते। ज्ञानं तेऽहं सविज्ञानम्। इदं वक्ष्याम्यशेषतः। यज्ञात्वा नेह भूयोऽन्यत्। ज्ञातव्यम् अवशिष्यते। मनुष्याणां सहस्रेषु। मनुष्याणां सहस्रेषु। कश्चिद् यतति सिद्धये। कश्चिद् यतति सिद्धये। यततामपि सिद्धानां। यततामपि सिद्धानां। कश्चिन्मां वेति तत्त्वतः। कश्चिन्मां वेति तत्त्वतः। मनुष्याणां सहस्रेषु। कश्चिद् यतति सिद्धये। यततामपि सिद्धानां। कश्चिन्मां वेति तत्त्वतः। भूमिरापो नलो वायुः। भूमिरापो नलो वायुः। कं मनो बुद्धिरेव च। कं मनो बुद्धिरेव च। अहंकार इति यं मे। अहंकार इति यं मे। भिन्ना प्रकृतिरस्तदा। भिन्ना प्रकृतिरस्तदा। भूमिरापो नलो वायुः। खं मनो बुद्धिरेव च। अहंकार इति यं मे। भिन्ना प्रकृतिरस्तदा। अपरेयमितस्त्वन्याम्। अपरेयमितस्त्वन्याम्। प्रकृतिं विद्धि मे पराम्। प्रकृतिं विद्धि मे पराम्। जीवभूतां महाबाहो। जीवभूतां महाबाहो। यये धन्दार्यते जगत्। यये धन्दार्यते जगत्। अपरेयमितस्त्वन्याम्। प्रकृतिं विद्धि मे पराम्। जीवभूतां महाबाहो। यये धन्दार्यते जगत्। एतद् योनीनि भूतानि। एतद् योनीनि भूतानि। सर्वनीत्युपधारय। सर्वनीत्युपधारय। अहं कृत्स्नस्य जगतः। अहं कृत्स्नस्य जगतः। प्रभवः प्रलयस्तथा। प्रभवः प्रलयस्तथा। एतद् योनीनि भूतानि। सर्वनीत्युपधारय। अहं कृत्स्नस्य जगतः। प्रभवः प्रलयस्तथा। मत्तः परतरन्नान्यत्। मत्तः परतरन्नान्यत्। किञ्चिदस्ति धनञ्जय। किञ्चिदस्ति धनञ्जय।
मयि सर्वमिदं प्रोतं मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव सूत्रे मणिगणा इव मत्तः परतरन्नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु प्रणवः सर्ववेदेषु शब्दके पौरुषं नृषु शब्दके पौरुषं नृषु रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दके पौरुषं नृषु पुण्यो गन्धः पृथिव्यां च पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु तपश्चास्मि तपस्विषु पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम् तेजस्तेजस्विनामहम् बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम् बलं बलवतां चाहं बलं बलवतां चाहं कामरागविवर्जितं कामरागविवर्जितं धर्माविरुद्धो भूतेषु धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ कामोऽस्मि भरतर्षभ बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ ये चैव सात्विका भावाः ये चैव सात्विका भावाः राजसास्तामसाश्च ये राजसास्तामसाश्च ये मत्त एवेति नान् विद्धि मत्त एवेति नान् विद्धि न त्वहन्तेषु ते मयि न त्वहन्तेषु ते मयि ये चैव सात्विका भावाः राजसास्तामसाश्च ये मत्त एवेति नान् विद्धि न त्वहन्तेषु ते मयि त्रिभिर्गुणमयैर्भावैः त्रिभिर्गुणमयैर्भावैः एभिः सर्वमिदं जगत् एभिः सर्वमिदं जगत् मोहितन्नाभिजानाति मोहितन्नाभिजानाति मामेभ्यः परमव्ययम् मामेभ्यः परमव्ययम् त्रिभिर्गुणमयैर्भावैः एभिः सर्वमिदं जगत् मोहितन्नाभिजानाति मामेभ्यः परमव्ययम् दैवी ह्येषा गुणमयी दैवी ह्येषा गुणमयी
मम माया दुरत्यया मम माया दुरत्यया मामेव ये प्रपद्यन्ते मामेव ये प्रपद्यन्ते मायामेतान्तरन्ति ते मायामेतान्तरन्ति ते दैवी येषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतान्तरन्ति ते न मां दुष्कृतिनो मूढाः न मां दुष्कृतिनो मूढाः प्रपद्यन्ते न राधमाः प्रपद्यन्ते न राधमाः माययापहृत यानाः माययापहृत यानाः आसुरं भावमाश्रिताः आसुरं भावमाश्रिताः न मां दुष्कृतिनो मूढाः प्रपद्यन्ते न राधमाः माययापहृत यानाः आसुरं भावमाश्रिताः चतुर्विधा भजन्ते मां चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ ज्ञानी च भरतर्षभ चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्तः तेषां ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोऽप्यर्थम् प्रियो हि ज्ञानिनोऽप्यर्थम् अहं स च मम प्रियः अहं स च मम प्रियः तेषां ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोऽप्यर्थम् अहं स च मम प्रियः उदारा सर्व एवैते उदारा सर्व एवैते ज्ञानी त्वात्मैव मे मतम् ज्ञानी त्वात्मैव मे मतम् आस्थितः स हि युक्तात्मा आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम् मामेवानुत्तमां गतिम् उदारा सर्व एवैते ज्ञानी त्वात्मैव मे मतम् आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम् बहूनां जन्मनामन्ते बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति वासुदेवः सर्वमिति समहात्मा सुदुर्लभः समहात्मा सुदुर्लभः बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति समहात्मा सुदुर्लभः कामैस्तैस्तैरितज्ञानाः कामैस्तैस्तैरितज्ञानाः प्रपद्यन्ते अन्यदेवताः प्रपद्यन्ते अन्यदेवताः तन्तन्नियममास्थाय तन्तन्नियममास्थाय प्रकृत्या नियता स्वया प्रकृत्या नियता स्वया कामैस्तैस्तैरितज्ञानाः प्रपद्यन्ते अन्यदेवताः
तन्तन्नियममास्थाय प्रकृत्या नियता स्वया यो यो यां यां तनुं भक्तः यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धां तस्य तस्याचलां श्रद्धां तामेव विदधाम्यहम् तामेव विदधाम्यहम् यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विदधाम्यहम् सतया श्रद्धया युक्तः सतया श्रद्धया युक्तः तस्याराधनमीहते तस्याराधनमीहते लभते च ततः कामान् लभते च ततः कामान् मयैव विहितान् हितान् मयैव विहितान् हितान् सतया श्रद्धया युक्तः तस्याराधनमीहते लभते च ततः कामान् मयैव विहितान् हितान् अन्तवत्तु फलं तेषाम् अन्तवत्तु फलं तेषाम् तद्भवत्यल्पमेधसाम् तद्भवत्यल्पमेधसाम् देवान् देवयजो यान्ति देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि मद्भक्ता यान्ति मामपि अन्तवत्तु फलं तेषां तद्भवत्यल्पमेधसाम् देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नम् अव्यक्तं व्यक्तिमापन्नम् मन्यन्ते माम बुद्धयः मन्यन्ते माम बुद्धयः परं भावमजानन्तः परं भावमजानन्तः ममाव्ययमनुत्तमम् ममाव्ययमनुत्तमम् अव्यक्तं व्यक्तिमापन्नं मन्यन्ते माम बुद्धयः परं भावमजानन्तः ममाव्ययमनुत्तमम् नाहं प्रकाशः सर्वस्य नाहं प्रकाशः सर्वस्य योगमाया समावृतः योगमाया समावृतः मूढो यन्नाभिजानाति मूढो यन्नाभिजानाति लोको मामजमव्ययम् लोको मामजमव्ययम् नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढो यन्नाभिजानाति लोको मामजमव्ययम् वेदाहं समतीतानि वेदाहं समतीतानि वर्तमानानि चार्जुन वर्तमानानि चार्जुन भविष्यानि च भूतानि भविष्यानि च भूतानि मां तु वेद न कश्चन मां तु वेद न कश्चन वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषसमुत्थेन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहम् सर्वभूतानि सम्मोहम् सर्गे यान्ति परन्तप सर्गे यान्ति परन्तप
इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ताः भजन्ते मां दृढव्रताः येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ताः भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मन् कर्म चाखिलम् जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विमुक्कृत्स्नम् अध्यात्मन् कर्म चाखिलम् साधिभूतादिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः साधिभूतादिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः. In the Srimad Bhagavad Gita, in the 18th chapter, Lord Krishna says this, 18:71. Shraddhavananasuyascha Shrinuyadapi yo narah sopi muktas shubhal lokan prapnuyat punya karmanam. Let's see the meaning. The person who has trust in this Shastra and who does not find fault with this Shastra, even if he merely listens to this teaching, let me repeat again, even if he merely listens to this teaching, he also on death would gain the auspicious worlds of those who do good karmas. Which means just listening to the Srimad Bhagavad Gita is a good karma. So, please subscribe to my YouTube channel Gita Reciting at Your Convenience. And more importantly, please like and share this video because you could be instrumental in helping somebody add a good karma in their account somewhere around the world. Hare Krishna.